ब्रह्मपुराणं सप्तत्यधिकशततमोऽध्यायः चक्षुस्तीर्थवर्णनं ब्रह्मोवाच चक्षुस्तीर्थं इति ख्यातं रूपसौभाग्यदायकं यत्र योगेश्वरो देवो गौतम्या दक्षिणेतटे पुरं भुवनमाख्यातं गिरिमूर्ध्न्यभिधीयते यत्रासौ भुवनो राजा क्षत्रधर्मपरायणः तस्मिन् पुरवरे कश्चित् ब्राह्मणो वृद्ध कौशिकः तत्पुत्रो गौतम इति ख्यातो वेदविदुत्तमः तस्य मातोर्मनोदोषात् विपरीतो भवद्विजः सखा तस्य वणिक् कश्चिन् मणिकुण्डल उच्यते तेन सख्यं द्विजस्यासीत् विषमं द्विजवैश्ययोः श्रीमद्दरिद्रयोर्नित्यं परस्परहितैषिणोः कदाचिद् गौतमो वैश्यं वित्तेशं मणिकुण्डलं प्राहेदं वचनं प्रीत्या रहस्तित्वा पुनः पुनः गौतम उवाच गच्छामो धनमादातुं पर्वतानो दधिनपि यौवनं तद्वृथा ज्ञेयं विना सौख्यानुकूल्यतः धनं विना तत्कथं स्यादहो धिनर्धनं नरम् धनं विना तत् कथं स्यात् अहो धिं निर्धनं नरम् ब्रह्मवाच कुण्डलो द्विजमाहेदं मत्पित्रोपार्जितं धनं बह्वस्ति किं धनेनाद्य करिष्ये द्विजसत्तम द्विज पुनरुवाचेदं मणिकुण्डलमोजसा गौतम उवाच धर्मार्थज्ञानकामानां कोणोत्तृप्त प्रशस्यते उत्कर्षप्राप्तिरेवैषां सख्ये श्लाघ्या शरीरिणां स्वेनैव व्यवसायेन धन्या जीवन्ति जन्तवः परदत्तार्थसन्तुष्टाः कष्टजीविन एव ते सपुत्र शस्यते लोके पितृभिश्चाभिनन्द्यते यः पैत्र्यमभिलिप्येत न वाचा पितुकुण्डल न पैत्र्यमभिलिप्सेत न वाचा पितुकुण्डल स्वबाहुबलमाश्रित्य योऽर्थानर्जयते सुतः सकृतार्थो भवेल्लोके पैत्र्यं वित्तं न तु स्पृशेत् स्वयमार्ज्य सुतो वित्तं पित्रे दास्यति बन्धवे तं तु पुत्रं विजानीयात् इतरो योनिकीटकः ब्रह्मोवाच एतच्छ्रुत्वा तु तद्वाक्यं ब्राह्मणस्याभिलाषिणः तथेति मत्वा तद्वाक्यं रत्नान्यादाय सत्वरः आत्मकीयाणि वित्ताणि गौतमाय न्यवेदयत् धनेनैतेन देशांश्च परिभ्रम्य यथा सुखम् धनान्यादाय वित्तानि
पुनरेश्यामहे गृहम् सत्यमेव वणिग्वक्ति सत्तो विप्रप्रतारकः पापात्मा पापचित्तं च न बुबोध वणिग्द्विजम् तो परस्पर मामंत्र्य माता पित्रो रजानतो देशाद्देशांतरं यातो धनार्थं तो वणिग्द्विजो वणिग्रस्तस्थितं वित्तं ब्राह्मणो हर्तुमिच्छति वणिग्रस्तस्थितं वित्तं ब्राह्मणो हर्तुमिच्छति ब्राह्मण उवाच येन केनाप्युपायेन तद्धनं हि समाहरे अहो पृथिव्यां रम्याणि नगराणि सहस्रशः इष्टप्रदात्र्य कामस्य देवता इव योषितः मनोहरास्तत्र तत्र सन्ति किं क्रियते मया धनमाहृत्य यत्नेन योषेभ्यो यदि दीयते भुज्यन्ते तास्ततो नित्यं सफलं जीवितं हि तत् भुज्यन्ते तास्ततो नित्यं सफलं जीवितं हि तत् नृत्यगीतरतो नित्यं पण्यस्त्रीभिरलङ्कृतः भोक्ष्ये कथं तु तद्वित्तं वैश्यान्मध्यस्थमागतम् ब्रह्मोवाच एवं चिन्तयमानोऽसौ गौतमप्रहसन्निव मणिकुण्डलमाहेदम् अधर्मा देवजन्तवः वृद्धिं सुखमभीष्टाणि प्राप्नुवन्ति न संशयः धर्मिष्ठा प्राणिनो लोके दृश्यन्ते दुःखभागिनः तस्माद्धर्मेण किं तेन दुःखैकफलहेतुना ब्रह्मोवाच नित्युवाच ततो वैश्यः सुखं धर्मे प्रतिष्ठितम् पापे दुःखं भयं शोक दारिद्र्यं क्लेश एव च यतो धर्मस्ततो मुक्तिः स्वधर्म किं विनश्यति ब्रह्मोवाच एवं विवदतोस्तत्र सम्परायस्तयोरभूत् यस्य पक्षो भवेज्जायान् परार्थमवाप्नुयात् प्रोच्चावकस्य प्राबल्यं धर्मिणो वाप्य धर्मिनः वेदात्तु लौकिकं ज्येष्ठं लोके धर्मात् सुखं भवेत् एवं विवदमानौता उच्यतु सकलाञ्जनान् धर्मस्य वाप्य धर्मस्य प्राबल्यमनयोर्भुवि तद्वदन्तो यथा वृत्तम् एवमुचतो रोजसा एवं तत्रोच्चिरे केचिद् ये धर्मेणानुवर्तिनः तैर्दुःखमनुभूयते पापिष्ठा सुखिनो जनाः सम्पराये धनं सर्वं जितं विप्रेण्यवेदयत् मणिमान् धर्मविच्छ्रेष्ठः पुनर्धर्मं प्रशंसति मणिमन्तं द्विजप्राह किं धर्ममनुशंससि ब्रह्मोवाच तथेति चेत्याह वैश्यो ब्राह्मण पुनरब्रवीत् ब्राह्मण उवाच चितं मया धनं वैश्य निर्लज्ज किं नो भाषसे मयैव विजितो धर्मो यथेष्ट चरणात्मना ब्रह्मोवाच
ब्राह्मण वच श्रुत्वा वैश्य सस्मित उचिवान। वैश्य वच पुलाका इव धान्येषु पुत्तिका इव पक्षिषु तथैव तान् सके मन्ये येषां धर्मो न विद्यते। चतुर्णां पुरुषार्थानां धर्म प्रथम उच्यते पश्चादर्थश्च कामश्च सद्धर्मो मयि तिष्ठति। कथं ब्रूषे द्विजश्रेष्ठ मया विजितमित्यदः। ब्रह्मोवाच द्विजो वैश्यं पुनप्राह हस्ताभ्यां जायतां पणः तथेति मन्यते वैश्यस्तौ गत्वा पुनरुचतुः। पूर्ववल्लौकिकान् गत्वा जितमित्य ब्रवीदि द्विजः। पूर्ववल्लौकिकान् गत्वा जितमित्य ब्रवीद्विजः करौ चित्वा ततप्राह कथं धर्मं तु मन्यसे। आक्षिप्तो ब्राह्मणेनैवं वैश्यो वचनमब्रवीत्। वैश्य उवाच धर्ममेव परं मन्ये प्राणे कंठ गतैरपि माता पिता सुहृद् बन्धुर् धर्म एव शरीरिणां। ब्रह्मवच एवं विवद मानवता वर्थवान् ब्राह्मणो भवत् विमुक्तो वैश्यकस्तत्र बाहुभ्यां च धनेन च। एवं भ्रमन्तो संप्राप्तो गंगां योगेश्वरं हरिं यद्रुच्चया मुनिश्रेष्ठ मितस्ता ऊच तु पुनः। वैश्यो गंगां तु योगेशं धर्ममेव प्रशंसति। अतिकोपा द्विजो वैश्यम् आक्षिपन् पुनरब्रवीत्। ब्राह्मण उवाच गतं धनं करौ छिन्ना ववशिष्ठो शुभिर्भवान् त्वमन्यता यदि ब्रूष आहरिष्येऽसि नाशिरः। ब्रह्मोवाच विहस्य पुनराहेदं वैश्यो गौतममञ्जसा। वैश्य उवाच धर्ममेव परं मन्ये यथेच्छसि तथा कुरु। ब्राह्मणांश गुरोन् देवान् वेदान् धर्मं जनार्दनम्। यस्तु निन्दयते पापो नासौ स्पृश्योत पापकृत्। उपेक्षणीयो दुर्वृत्तः पापात्मा धर्मदूषकः। ब्रह्मोवाच ततप्राह स कोपेन धर्मं यद्यनुशंससि आवयो प्राणयोरत्र पणस्यादिति वै मुने। एवमुक्ते गौतमेन तथेत्याह वणिक्तदा पुनरप्युचतुर्भौ लोकां लोकस्ततोचिरे। योगेश्वरस्य पुरतो गौतम्या दक्षिणे तटे तं निपात्य शिवं विप्रश्चक्षुरुत्पाट्य चाब्रवीत्। विप्र उवाच गतो सीमां दशां वैश्य नित्यं धर्म प्रशंसया। गतं धनं गतं चक्षुश्छेदितो कर पल्लवो पृष्टोऽसि मित्र गच्छामि मैवं ब्रूय कथान्तरे। ब्रह्मोवाच तस्मिन् प्रयाते वैश्योऽसौ चिन्तयामास चेतसि हा कष्टं मे किमभवद् धर्मैक मनसो हरे। सकुण्डलो वणिक् श्रेष्ठो निर्धनो गत बाहुकः
गतनेत्र शुचं प्राप्तो धर्ममेवानो संस्मरन् एवं बहु विधाम चिंताम कुर्वन्नास्ते महीतले निश्चेष्टोऽथ निरुत्साहः पतित शोक सागरे दिनावसाने शर्वर्याम उदिते चंद्रमंडले एकादश्याम शुक्लपक्षे तत्रायाति विभीषणः सत्तु योगेश्वरं देवं पूजयित्वा यथाविधि स्नात्वा तु गौतमीं गंगां सपुत्रो राक्षसैर्वृतः विभीषणस्य हि सुतो विभीषण इवापरः वैभीषणीरिति ख्यातस्तम पश्यद्दुवाचः वैश्यस्य वचनं श्रुत्वा यथावृत्तं स धर्मवेत् पित्रे निवेदयामास लंकेशाय महात्मने सत्तो लंकेश्वर प्राह पुत्रं प्रीत्या गुणाकरं विभीषण उवाच श्रीमान् रामो मम गुरोस्तस्य मान्य सखा मम हनुमानिति विख्यातस्तेनानीतो गिरिर्महान् पुरा कार्यान्तरे प्राप्ते सर्वौषध्याश्रयोचलः जाते कार्ये तमादाय हिमवन्तमथागमत् विशल्यकरणी चेति मृतसञ्जीवनीति च तदानीय महाबुद्धि रामाया क्लिष्ट कर्मणे निवेदयित्वा तत्साध्यं तस्मिन् वृत्ते समागतः पुनर्गिरिं समादाय आगच्छद्देव पर्वतम् तामानीयस्य हृदये निवेशय हरिं स्मरन् तत प्राप्स्यत्ययं सर्वं अपेक्षित मुदारधीः गच्छतस्तस्य वेगेन विशल्यकरणी पुनः अपतत् गौतमीतीरे यत्र योगेश्वरो हरिः वैभीषणीरुवाच तामोषधीं मम पितर्दर्शयाशो विलम्ब माम् परार्तिशमनादन्य श्रेयो न भुवनत्रये ब्रह्मोवाच विभीषणस्थतेत्युक्त्वा तां पुत्रस्याप्य दर्शयत् इषे त्वेत्यस्य वृक्षस्य शाखां चिच्छेद तत्सुतः वैश्यस्य चापि वैप्रीत्या संतपरहितेरताः विभीषण उवाच यत्रापतन्नगे चास्मिन् सवृक्षस्तु प्रतापवान् तस्य शाखां समादाय हृदयस्य निवेशय तत्पृष्ट मात्र एवासौ स्वकं रूपमवाप्नुयात् ब्रह्मोवाच एतच्छ्रुत्वा पितुर्वाक्यं वैभीषणीरुदारधीः तथा चकार वै सम्यक् काष्ठखण्डं न्यवेशयत् हृदये सतो वैश्योऽपि चक्षु सकरोऽभवत् मणिमन्त्रौषधीनां हि वीर्यं कोऽपि न बुध्यते तदेव काष्ठमादाय धर्ममेवाणो संस्मरन् स्नात्वा तु गौतमीं गंगां तथा योगेश्वरं हरिम् नमस्कृत्वा पुनरगात् काष्ठ कण्डेन वैश्यकः परिभ्रमन् नृपपुरं महापुरमिति श्रुतं
महाराज इति ख्यातस्तत्र राजा महाबलः तस्य नास्ति सुतः कश्चित् पुत्रिका नष्ट लोचना सैव तस्य सुता पुत्रस्तस्यापि व्रतमीदृशम् देवो वा दानवो वापि ब्राह्मण क्षत्रियो भवेत् वैश्यो वा शूद्रयोनिर्वा सगुणो निर्गुणोऽपि वा तस्मै देया इयं पुत्री यो नेत्रे आहरिष्यति राज्येन सह देयम् इति राजा ह्यघोषयत् अहर्निशमसौ वैश्यः श्रुत्वा घोषमथा ब्रवीत् वैश्य उवाच अहं नेत्रे आहरिष्ये राजपुत्र्या असंशयम् ब्रह्म उवाच तं वैश्यं तरसादाय महाराज्ञे न्यवेदयत् तत्काष्ठस्पर्शमात्रेण सनेत्रा भूनृपात्मजा ततः स विस्मयो राजा को भवानिति च ब्रवीत् वैश्यो राज्ञे यथावृत्तं न्यवेदय दशेषतः वैश्य उवाच ब्राह्मणानां प्रसादेन धर्मस्य तपसस्तथा दानप्रभावाद् यज्ञैश्च विविधैर्भूरि दक्षिणैः दिव्यौषधिप्रभावेन मम सामर्थ्यमीदृशम् ब्रह्मोवाच एतद्वैश्यवच श्रुत्वा विस्मितो भून्महीपतिः राजोवाच अहो महानो भावोऽयं प्रायो वृन्दारको भवेत् अन्यत्तैत्तादृगन्यस्य सामर्थ्यं दृश्यते कथम् अन्यथैतादृगण्यस्य सामर्थ्यं दृश्यते कथम् तस्मादस्मै तु तां कन्यां प्रदास्ये राज्ये पूर्विकाम् ब्रह्मोवाच इति संकल्प्य मनसि कन्यां राज्यं च दत्तवान् विहारार्थं गतस्वैरं परं खेदमुपागतः न मित्रेण विना राज्यं न मित्रेण विना सुखम् तमेव सततं विप्रं चिन्तयन् वैश्यनन्दनः एतदेव सुजातानां लक्षणं भुवि देहिनां कृपार्द्रं यन्मनो नित्यं तेषामप्यहितेषु हि कृपार्द्रं यन्मनो नित्यं तेषामप्यहितेषु हि महान् रूपो वनं प्रायात् स राजा मणिकुण्डलः तस्मिन् शासति राज्यं तु कदाचित् गौतमं द्विजम् कृतस्वं द्यूतकैपापैरपश्यन् मणिकुण्डलः तमादाय द्विजं मित्रं पूजयामास धर्मवेत् धर्माणां तु प्रभावं तं तस्मै सर्वं न्यवेदयत् स्नापयामास गङ्गायां तं सर्वाघनिवृत्तये तेन विप्रेण सर्वैस्तैः स्वकीयैर्गोत्रजैर्वृतः वैश्यै स्वदेशसम्भूतैर्ब्राह्मणस्य तु बान्धवैः वृद्धकौशिकमुख्यैश्च तस्मिन् योगेश्वरान्तिके यज्ञानिष्ट्वा असुरान् पूज्य ततः स्वर्गमुपेयिवान् ततः प्रभृति तत्तीर्थं मृतः सञ्जीवनं विदुः चक्षुस्तीर्थं स योगेशं स्मरणादपि पुण्यदम् मन प्रसाद जननम् सर्वदुर्भावनाशनम्।
मन प्रसाद जननम सर्व दुर्भाव नाशनम। इति श्री ब्राह्मी महापुराणे सप्तत्यधिक शततमोऽध्यायः।